वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तन्नमामि गजाननम्। अयि भोः संस्कृतप्रणयिनः मित्राणि, भाषासु मुख्या मधुरा दिव्या गीर्वाणभारती। तत्रापि काव्यं मधुरं, तत्रापि च सुभाषितम्। संस्कृतसाहित्ये सुभाषितानां महत्त्वपूर्णं स्थानं वर्तते। शोभनं भाषितं सुभाषितम्। अस्माकं जीवने यानि मौल्यानि आवश्यकानि तानि सुभाषितद्वारा दत्तमस्ति। अनेकेषां कवीनां ग्रन्थेषु सुभाषितानि दृश्यन्ते। तथैव अनेके सुभाषितग्रन्थाः अपि उपलभ्यन्ते। तादृशग्रन्थेषु राज्ञा भर्तृहरिणा विरचितं नीतिशतकं बहु मुख्यं वर्तते। अस्मिन् ग्रन्थे शतेषु श्लोकेषु नीतिः बोधितः अस्ति कविना। राजा भर्तृहरिः उज्जयिन्याः नृपः आसीत्। तस्य कालः सामान्यतः षष्ठशतमानम् इति विद्वांसः वदन्ति। तेन शतकत्रयं विरचितम्। नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकम् इति शतकत्रयम् अनेन कविना विरचितमस्ति। तत्र नीतिशतकं बहु प्रसिद्धम्। तेन वाक्यपदीयम् इति कश्चन व्याकरणग्रन्थः अपि रचितः अस्ति। सः कविः वैयाकरणः वेदान्ती च आसीत्। अद्य आरभ्य तस्य नीतिशतकस्य पद्यानाम् अनुसन्धानं वयं कुर्मः। आरम्भे सः मङ्गलाचरणं करोति। ग्रन्थादौ ग्रन्थमध्ये ग्रन्थान्ते च मङ्गलाचरणं करणीयम् इति महाभाष्यकारेण अपि उक्तमस्ति। ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं देवताप्रार्थना कविभिः सर्वदा क्रियते। मङ्गलाचरणं त्रिविधं भवति। आशीर्नमस्क्रिया वस्तुनिर्देशो वापि तन्मुखम् इति महाकविना दण्डिना उक्तमस्ति। आशीर्वादात्मकं भवेत् अथवा नमस्क्रियात्मकं भवेत् अथवा मङ्गलाचरणे वस्तुनिर्देशः भवेत्। अत्र कविः नमस्क्रियारूपं मङ्गलाचरणं करोति। कविः वेदान्ती आसीत् इति मया उक्तम्। तदनुसारं सः परब्रह्मणः एव नमस्कारम् अत्र करोति। वयं पश्यामः। तस्य मङ्गलाचरणपद्यं शृणुमः। संस्कृतसङ्गीतविद्वान् डॉक्टर कृ गणपतिभट्टमहोदयः एतं पद्यं गीतवान् अस्ति। वयं शृणुमः। अथ भर्तृहरिकृतं नीतिशतकम्
दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। अत्र कविना चतुर्भिः पदैः परमात्मा वर्णितः अस्ति। तत्र प्रथमपदमस्ति चिन्मात्रमूर्तिः। परमात्मा चिन्मयरूपः अस्ति। चिदेव चिन्मात्रं चिन्मात्रं मूर्तिः यस्य तत् तत्तत्त्वम् इत्यर्थः। चित् नाम ज्ञानम् अथवा चैतन्यम्। प्रेक्षोपलब्धि चित् संवित् प्रतिप्रज्ञप्ति चेतना इति अमरकोशे उक्तमस्ति। परमात्मा चैतन्यरूपः अस्ति अथवा ज्ञानस्वरूपः अस्ति। ज्ञानेन एव सः अधिगम्यः अपि अस्ति। एतस्य पदस्य पुनः विशेषणानि सन्ति। कीदृशमूर्तिः? दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये इति उक्तम्। एषा मूर्तिः, मूर्तिः नाम कायः अथवा देहः। कायो देहः क्लीबपुंसोः स्त्रियां मूर्तिस्तनुस्तनूः इति अमरकोशे उक्तमस्ति। कीदृशी मूर्तिः अस्ति? दिक्कालाद्यनवच्छिन्ना मूर्तिः। दिक् नाम पूर्वादिदिशः। दिक् च कालः च दिक्कालौ अथवा दिशः कालाः च दिक्कालाः। दिशः पूर्वादयः, कालाः भूतः, वर्तमानः, भविष्यत् इत्यादयः। एवं दिक्कालाद्यनवच्छिन्न, दिक्कालादयः दिशः कालश्च दिक्कालाः। दिक्कालाः आदौ येषां ते दिक्कालादयः तेषाम् इत्यर्थः। दिक्कालाद्यनवच्छिन्न नाम अतीतः, अपरिमितः परमात्मा अथवा परमात्मनः मूर्तिः दिगतीता अस्ति। अस्माकं देहः कस्मिंश्चित् प्रदेशे भवति, परन्तु परमात्मा तथा नास्ति। सः पूर्वस्यां दिशि अपि भवति, उत्तरदिशि अपि भवति, पश्चिमदिशि अपि भवति, एवं कुत्रापि भवितुमर्हति। नाम सर्वत्र व्याप्तः अस्ति। तथैव कालः। वयं भूते आस्म, वर्तमाने स्मः, भविष्यति भविष्यामः, परन्तु निश्चितं नास्ति। परमात्मा तु अनादिः अस्ति, अनन्तः अपि अस्ति। भूते वर्तमाने भविष्यति च सः अस्ति एव, तस्य अस्तित्वम् अस्ति। अतः सः कालातीतः अपि अस्ति। गणेशाथर्वशीर्षे परमात्मनः वर्णनं वयं श्रुतवन्तः। तत्र देहत्रयातीतः, कालत्रयातीतः, अवस्थात्रयातीतः इत्यादिभिः पदैः सः वर्णितः अस्ति।
अत्र दिक्कालादयः आदिशब्देन अवस्थात्रयं बाल्यं यौवनं वृद्धाप्यम् इति, गुणत्रयं सत्त्वरजस्तमो गुणाः एते ग्राह्याः। अतः परमात्मा अथवा परमात्मनः मूर्तिः दिगतीता अस्ति, कालातीता अस्ति, गुणातीता अस्ति, अवस्थातीता अस्ति। एवं विशिष्टा इयं मूर्तिः परमात्मनः। पुनः एकं विशेषणमस्ति अनंत। इयं मूर्तिः अनंता अस्ति, अपारा अस्ति, पारं नास्ति। यस्य आदिः भवति तस्य अन्त्यं भवति, यस्य आदिः न भवति तस्य अन्त्यमपि न भवति। परमात्मा सर्वत्र व्याप्तः अस्ति, सर्वेषु कालेषु व्याप्तः अस्ति इति कारणतः सः अनन्तः अस्ति, अपरिमितः अस्ति। तादृशमूर्तिः परमात्मनः अस्ति। अतः दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये नमः। अत्र मूर्तिने नमः इत्यपि प्रयोगः साधु भवति। किञ्चित् अग्रे गच्छामः। स्वानुभूत्यैकमानाय। स्वानुभूतिः, परमात्मनः दर्शनं कथं भवति? स्वानुभूत्या भवति। अत्र स्वानुभूत्यैकमानाय, मान नाम मीयते अनेन इति मानम्, प्रमाणम् इत्यर्थः। मा धातोः ल्युट् इति प्रत्ययः अस्ति। अनेके अनेकानि प्रमाणानि स्वीकुर्वन्ति। प्रत्यक्षमेकं प्रमाणाः चार्वाकाः। तत्र तार्किकाः 4 प्रमाणानि स्वीकुर्वन्ति। प्रत्यक्षम्, अनुमानम्, उपमानम्, शाब्दम् इति। एवं भिन्नैः जनैः भिन्नानि प्रमाणानि स्वीकृतानि सन्ति दर्शनार्थम्। अत्र वेदान्तिनः मतमस्ति परमात्मनः दर्शनं स्वानुभूत्या भवति। अत्र गुरुः परमात्मनः दर्शनार्थं साहाय्यं कुर्यात्, मार्गदर्शनं कुर्यात्, परन्तु दर्शनं तु स्वेन एव करणीयं भवति। आध्यात्मसाधनद्वारा स्वानुभूत्या एव परमात्मनः दर्शनं करणीयं भवति। अतः स्वानुभूतिः एव तस्य अस्तित्वस्य प्रमाणं भवति। स्वस्य अनुभूतिः स्वानुभूतिः। परमात्मनः स्वरूपज्ञानं नाम स्वस्य स्वरूपज्ञानमेव। अत्र स्वानुभूत्यैकमानाय, एकमानाय इति उक्तमस्ति। एके मुख्यान्य केवलाः इति अमरकोशे उक्तमस्ति। एक नाम अत्र मुख्यम् इत्यर्थः। स्वानुभूतिः एव मुख्यं प्रमाणम् परमात्मनः दर्शनार्थम्।
स्वानुभूत्यैकमानाय इति चतुर्थी विभक्तिः उपयुक्तः अस्ति, यतः नमः इत्यव्ययेन सह तस्य सम्बन्धः अस्ति। पुनः उक्तमस्ति शान्ताय। परमात्मा शान्तस्वरूपः अस्ति। शम् इति धातुः क्तप्रत्ययः अत्र अस्ति। तस्य स्वरूपं शान्तस्वरूपम्। प्रशान्तः अस्ति सः, शान्तिं ददाति, तथैव सर्वदा शान्ततया तिष्ठति। पुनः उक्तमस्ति तेजसे। तेजोरूपः सः। तेजः नाम प्रकाशः। उपनिषदि अपि वर्णितमस्ति, तस्य भासा सर्वमिदं विभाति। परमात्मनः तेजसा एव सूर्यः, चन्द्रः, अग्निः एतेषां सर्वेषामपि प्रकाशः भवति। अतः तादृशः तेजोरूपः परमात्मा भवति। एवं परमात्मा दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तिः अस्ति। स्वानुभूत्यैकमानः अस्ति। शान्तः अस्ति। निष्फलं, निष्क्रियं, शान्तं, निरवध्यं, निरञ्जनम् इति श्रुतौ अपि तस्य वर्णनमस्ति। तथैव तेजोरूपः अस्ति। यथा वेदान्तपञ्चदश्यां वर्णितमस्ति, देशकालान्यवस्तूनां कल्पितत्वाच्च मायया न देशादिकृतोऽन्तोऽस्ति ब्रह्मानन्त्यं स्फुटं तथा। एषः एव भावः कविना अपि अस्मिन् मङ्गलाचरणपद्ये व्यक्तीकृतः अस्ति। इदं पद्यम् अनुष्टुप् छन्दसि निबद्धम् अस्ति। स्वभावोक्ति नाम अलङ्कारः अत्र दृश्यते। स्वभावोक्तिर्दुरूहार्थस्वक्रियारूपवर्णनम्। परमात्मनः रूपस्य क्रियायाः च वर्णनम् अत्र अस्ति इति कारणतः अत्र स्वभावोक्ति अलङ्कारः। पुनः एकवारं पद्यं पठन्तु। दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्यैकमानाय नमः शान्ताय तेजसे। इदं भर्तृहरेः नीतिशतकस्य प्रथमं पद्यं। श्वः द्वितीयपद्यस्य अनुसन्धानं कुर्मः। सर्वेभ्यः धन्यवादाः। शुभं भवतु।